भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः व्यशेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्चो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ओमित्येतदक्षरमिदम् सर्वम् तस्योपव्याख्यानम् भूतम् भवद्भविष्यदिति सर्वमोङ्कार एव यच्चान्यत्रिकालातीतम् तदप्योङ्कार एव सर्वम् ह्येतद्ब्रह्मा अयमात्मा ब्रह्मा सोऽयमात्मा चतुष्पात् जागरितस्थानो बहिः प्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः स्थूलभुक् वैश्वानरः प्रथमः पादः स्वप्नस्थानोऽन्तः प्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः प्रविविक्तभुक् तैजसो द्वितीयः पादः यत्र सुक्तो न कञ्चन कामम् कामयते न कञ्चन स्वप्नम् पश्यति सुषुप्तम् सुषुप्तस्थान एकीभूतः प्रज्ञानघन एव आनन्दमयो ह्यानन्दभुक्चेतो मुखः प्राज्ञस्तृतीयः पादः एष सर्वेश्वर एष सर्वज्ञः एषोऽन्तर्याम् एष योनिः सर्वस्य प्रभवाप्ययोगिभूतानाम् नान्तः प्रज्ञम् न बहिः प्रज्ञम् नोभयतः प्रज्ञम् न प्रज्ञानघनम् न प्रज्ञम् नाप्रज्ञम् अदृश्यमव्यवहार्यमग्राह्यमलक्षणमचिन्त्यमव्यपदेश्यम् एकात्मप्रत्ययसारम् प्रपञ्चोपशमम् शान्तम् शिवम् अद्वैतम् चतुर्थम् मन्यन्ते स आत्मा स विज्ञेयः सोऽयमात्माध्यक्षरमोङ्कारोऽधिमात्रम् पादा मात्रा मात्राश्च पादा अकार उकारो मकार इति जागरितस्थानो वैश्वानरो अकारः प्रथमा मात्राप्ते आधिमत्वाप्नोति ह वै सर्वान् कामानादिश्च भवति य एवं वेद स्वप्नस्थानस्थैजस उकारो द्वितीया मात्रोत्कर्षात् उभयत्वात्वोत्कर्षति ह वै ज्ञानसन्ततिम् समानश्च भवति नास्य अब्रह्मवित्कुले भवति य एवं वेद सुषुप्तस्थानः प्राज्ञः मकारस्तृतीया मात्रा मितेरपीतेर्वा विनोति ह वा इदम् सर्वमपीतिश्च भवति य एवं वेद अमात्रश्चतुर्थो व्यवहार्यः प्रपञ्चोपशमः शिवोऽद्वैतः एवमोङ्कार आत्मैव संविशति आत्मनात्मानम् य एवं वेद भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः व्यशेम देवहितम् यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 हरिः ॐ।